उदागरादमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नतासुभासुनाशकं नमामि तं विनायकम् नमामि तं विनायकम् न तेतरादिभीकरं नवोभितार्कभास्वरं नमः सुरारिनिर्झरं नदातिकापदुत्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैतकुञ्जरं धरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपावरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरां तनोक्तिभाजनं पुरारिपूर्वनं धनं सुरारिगर्वचर्वणम् प्रवञ्चनाशभीषणं धनघ्नयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तिदन्तकान्तमन्तकान्तकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कृन्तनम् हृदं तरे निरन्तरं वसन्तमेव योगिनां तमेकमेव चिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिरैपुपैति सोचिरात्।